Welcome to EPG पाठशाला. EPG पाठशालायां भवतां समेषां हार्दं व्याहरामि. अहं BV वेङ्कटरमणः कर्नाटकसंस्कृतविश्वविद्यालये सहाचार्यपदे कार्यं कुर्वाणः लघुमञ्जूषा ग्रन्थे अपभ्रंशेषु शक्तिविचारः इति शीर्षकम् अधिकृत्य किञ्चित् भवतां पुरतः उपस्थापयितुम् इहागतोऽस्मि. प्रिय छात्राः, शक्तेः स्वरूपं किमिति निरूप्य तद्ग्राहकञ्च तादात्म्यम् इति प्रतिज्ञाय तादात्म्यस्वरूपं विस्तरेण प्रतिपादितं नागेशेन. शब्दार्थयोः तादात्म्यस्वीकारे शब्दप्रामाण्यं भज्येत इति शङ्कायां विगते पाठे शब्दस्य प्रामाण्यसमर्थनमधिकृत्य महान् विचारः कृतः. शक्तिप्रकरणे प्रवर्तमाने सति शब्दप्रामाण्यसमर्थनस्य का संगतिरिति च विगते पाठे परिशीलितम्. यद्यपि शब्दप्रामाण्यमिति एकमेव विषयमवलम्ब्य पाठः प्रवृत्तः, तथापि शक्तिप्रकरणस्य शब्दप्रामाण्यस्य च प्रासङ्गिकी संगतिरिति च तत्र निरूपितम्. किन्तु इदानीं पाठ्यमानः पाठः अपभ्रंशेषु शक्तिविचारः इति शीर्षकः न प्रासङ्गिकसङ्गतिमान् अपि तु मूलविषयसम्बद्ध एव. न प्रासङ्गिकसङ्गतिमनुश्रित्य प्रवर्तते. शक्तिस्वरूपनिर्णय अनन्तरं तस्याः आश्रयः कः इति आश्रयाकाङ्क्षा जायते इति तु निर्विवादमेव. शक्तेराश्रयः कः? केवलं साधुशब्दा एव आश्रयाः वा उत असाधुशब्दा अपि आश्रयाः इति आकाङ्क्षा उपशमनाय पाठोऽयं प्रवर्तते. पाठस्यास्य शीर्षकं स्पष्टं मुक्तसंशयं च वर्तते. तस्मात् छात्राः शीर्षकश्रवणमात्रेण जानन्ति यत् किमस्य पाठस्य उद्देश्यमिति. यद्यपि अपभ्रंशेषु शक्तिविचारः इति शीर्षकमस्ति, तथापि न तन्मात्रमत्र बोध्यते. अपि तु नैयायिकाः किमर्थम् अपभ्रंशेषु शक्तिं नाङ्गीकुर्वन्ति, यदि नाङ्गीकुर्वन्ति तर्हि असाधुशब्दं श्रुत्वा जायमाना प्रतीतिः कथम् उपपाद्यते तन्मते इत्यादि विचाराणां बोधनमपि अस्य पाठस्य उद्देश्यमेव. एवं तस्मिन्नेव प्रसङ्गे तन्मते व्युत्पन्नानां कथम् असाधुशब्देभ्यो बोधो भवति, अव्युत्पन्नानां कथं बोधो भवति, तत्सर्वस्यापि निरासः कथं नागेशेन क्रियते इति प्रतिपादनमस्य पाठस्य मुख्यानि उद्देश्यानि. तत्र तत्र वाक्यपदीये भर्तृहरिणा कारिकारूपेण नैयायिकमतमनूदितं वर्तते. अतो नैयायिकमतप्रतिपादनसन्दर्भे तेषां श्लोकानां नागेशेन उल्लिखितानाम् अत्र विवरणञ्च पाठस्यास्य उद्देश्यानि सन्ति. यथा अस्माभिरिदानीमुक्तम् अपभ्रंशे शक्तिविचारः इति, तद्विषये प्रथमतः वैयाकरणमतं किमस्ति इति वैयाकरणमतं पश्यामः. शब्दाः द्विविधाः, साधवः असाधवः इति. तत्र शब्दार्थयोर्मध्ये विद्यमानः वाच्यवाचकभावापरपर्यायः शक्त्याख्यः सम्बन्धविशेषः साधुशब्देषु इव अपशब्देष्वपि समानः. तस्मात् अपभ्रंशेष्वपि शक्ति स्वीकर्तव्या इति नागेशसिद्धान्तः. यतोहि शक्तिग्रहं व्याकरण उपमानकोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति शक्तिग्राहकानि विद्वद्भिः प्रदर्शितानि. तेषु शक्तिग्राहकेषु व्यवहारः इति यः शक्तिग्राहको वर्तते सः सर्वेषामपेक्षया मुख्यः. अतएव
शक्तिग्राहकशिरोमणिरिति तस्य व्यवहारः। तादृशव्यवहारः बालानां साधुशब्देषु इव सर्वेषामपेक्षया मुख्यः। अतएव शक्तिग्राहकशिरोमणिरिति तस्य व्यवहारः। तादृशव्यवहारः बालानां साधुशब्देषु इव असाधुशब्देष्वपि शक्तिं ग्राहयति। तथा हि व्यवहारो नाम वृद्धव्यवहारः यदि प्रयोजकवृद्धेन घटमानयेति प्रयुक्ते सति प्रयोज्यवृद्धः घटमानयति, अनन्तरं गां बधानेति प्रयुक्ते सति गां बध्नाति च, तदा आवाप उद्वापाभ्यां तटस्थः घटशब्दस्य घटत्वावच्छिन्ने गोशब्दस्य गोत्वावच्छिन्ने च शक्तिं गृह्णाति। एवं रीत्या व्यवहारस्य शक्तिग्राहकत्वं बोद्धव्यम्। अयं च व्यवहारः अपभ्रंशेषु प्रादेशिकभाषासु च समानः। यदि कश्चन घटशब्दस्थाने गगरीशब्दं प्रयोज्य गगरीमानयेति प्रयुङ्क्ते, तदा यथा कथञ्चित् प्रयोज्यवृद्धः तस्माद्वाक्याद् अर्थमवगम्य घटमानयति चेत् तदा तेन वृद्धव्यवहारेण तटस्थस्तु गगरीति शब्दस्यापि घटत्वावच्छिन्ने शक्तिं गृह्णाति। अतः यथा व्यवहारस्य साधुशब्दे ग्राहकत्वं तथैव असाधुशब्दस्यापि शक्तिग्राहकत्वमिति अपभ्रंशेष्वपि शक्ति स्वीकर्तव्येति नागेशस्य मतम्। न केवलं नागेशस्य अपितु वैयाकरणानां समेषां मतम्। प्रकृते तदीयग्रन्थः पाठ्यमान इति हेतोः नागेशमतमिति उक्तं तावदेव। अत्र च न केवलं वृद्धव्यवहारमात्रं प्रमाणम् अपितु पतञ्जलिमहर्षि सम्मतिश्च वर्तते। तथा हि पस्पशाह्निके महाभाष्ये साधुशब्दानां ज्ञानात् धर्मो भवति उत असाधुशब्दानां प्रयोगात् धर्मो भवति वेति विचारः कृतः। तत्र च विचारसन्दर्भे साधुशब्देभ्यः असाधुशब्देभ्यश्च अर्थावगतिः समाना वर्तते। एवञ्च असाधुशब्देभ्योऽपि अर्थावगतौ सत्यां तर्हि साधुशब्दानां निष्पत्तये अथवा संस्काराय च शास्त्रं किमर्थमारम्भणीयं, व्याकरणशास्त्रेण च किं क्रियते इति प्रश्ने समानायामर्थावगतौ शास्त्रेण धर्मनियमः क्रियते इति वार्तिकमेकं प्रणीतम्। तस्य च अयमर्थः महाभाष्यकृतोक्तः यत् समानायामर्थावगतौ शास्त्रेण धर्मनियमः क्रियते इति। अर्थावगतौ समानायाञ्चेदपि शास्त्रेण व्याकरणेन धर्मनियमः क्रियते, साधुभिरेव भाषितव्यं तदैव धर्मः उत्पद्यते न असाधुभिः इति धर्मनियमः क्रियते इति। यथा क्षुन्निवृत्तये रागतः प्राप्तानां समेषां भक्षणं कर्तुं शक्यते, तथापि पञ्चनखाभक्ष्याः इति पञ्चानां पञ्चनखानां भक्षणेनैव क्षुन्निवृत्तिः कार्या इति नियमः क्रियते। तथा प्रकृते साधुशब्देभ्यः असाधुशब्देभ्योऽपि अर्थावगतौ समानायां सत्यां व्याकरणशास्त्रेणापि धर्मनियमः क्रियते, साधुभिरेव भाषितव्यमिति। अस्तु, एतावत्पर्यन्तं भाष्यस्य प्रसङ्गः वर्णितः। तद्भाष्यस्य अस्माकं पाठस्य च कः सम्बन्धः इति चेत् तत्र स्पष्टमुक्तमस्ति यत् समानायामर्थावगतौ इति। किमुक्तं? समानायामर्थावगतौ असाधुशब्देभ्योऽपि अर्थावगतिः समाना इत्युक्तत्वात् असाधुशब्दानाम् अपभ्रंशानामपि शक्तिरस्ति इति भाष्यसम्मतम् इति ज्ञातुं शक्यते। अतो वैयाकरणैः अपभ्रंशानामपि शक्तिमिच्छन्ति इति वैयाकरणमतम्। इदानीं वैयाकरणमतं दृष्टम्। अपभ्रंशेषु शक्तिविषये किं वैयाकरणाः कथयन्ति इति।
इदानीं नैयायिकमतं पश्यामः। अपभ्रंशानां शक्तिरस्ति न वा इत्यत्र वैयाकरणानां मुख्याः पूर्वपक्षिणः नैयायिकाः। ते तावत् अपभ्रंशानां शक्तिं नाङ्गीकुर्वन्ति। यतोहि तन्मते शक्तत्वं हि साधुत्वं। यदि अपभ्रंशानामपि शक्ति स्वीक्रियेत तदा शक्तत्वाविशेषात् साधुशब्दा इव अपभ्रंशानामपि साधुत्वं स्यात्। तच्च न उभयसम्मतम्। वैयाकरणमते तु शक्तत्वमेव साधुत्वम् इति नास्ति, किन्तु व्याकरणसंस्कृतत्वमेव साधुत्वम् अस्मन्मते। वैयाकरणमते अपभ्रंशानां शक्तिस्वीकारेऽपि तेषां व्याकरणसंस्कृतत्वाभावादेव साधुत्वापत्तिः परिहर्तुं शक्या। अतो वैयाकरणाः अपभ्रंशानामपि शक्तिं स्वीकुर्वन्ति इति उभयोर्मध्ये मुख्यो भेदः। अस्तु यत्किञ्चित्, किन्तु नैयायिकाः यदि अपभ्रंशानां शक्तिं नाङ्गीकुर्वन्ति चेत् तदा गगरीतिशब्देभ्यः अर्थप्रतीतिः कथं जायते, घड़ा इत्यादि भाषाशब्दानाम् अर्थबोधकत्वं लोके प्रसिद्धं कथम् उपपद्यते इत्यादि प्रश्नाः नैयायिकान् बाधन्ते। तत्र विषये एतेषां प्रक्रिया इत्थं वर्तते। शक्तत्वमेव साधुत्वमिति स्वीकारात् साधुशब्दानामेव शक्तिः, अपभ्रंशानां तु असाधुत्वादेव न शक्तिः। किन्तु लोके यदनुभूयते असाधुशब्दश्रवणेनाप्यर्थप्रतीतिः इति, भाषादिशब्दानां श्रवणेनापि अर्थप्रतीतिरिति, तच्च कथम् उपपद्यते इति चेत् इत्थं पुरुषाः द्विविधाः, व्युत्पन्नाः पण्डिताः, अव्युत्पन्नाः पामराः। तत्र व्युत्पन्नानां तावत् साधुशब्दज्ञानं तु वर्तते एव। अतः यदा कदापि असाधुशब्दश्रवणं भवति अथवा अपभ्रंशशब्दश्रवणं भवति तदा असाधुशब्दः साधुशब्दं स्मारयति। एवं रीत्या स्मारितः साधुशब्दः अर्थोपस्थितिं जनयति। अतः तत्रापि साधुशब्दानामेव अर्थोपस्थापकत्वं न तु असाधुशब्दानामिति तेषु शक्तिकल्पनायाः अपेक्षैव नास्ति। असाधुशब्दाः साधुशब्दान् कथं स्मारयन्ति? यतोहि एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकं। प्रकृते च साध्वसाध्वोः सम्बन्धादर्शनात् कथं स्मारकत्वमेषाम् इति चेत् सादृश्यमेव सम्बन्धः, स्वघटकयत्किञ्चिद्वर्णवत्वमेव सम्बन्धः। यथा घड़ा इत्यनेन घट इत्यस्य ज्ञानं। घट इति शब्दघटकवर्णवत्वं घड़ा इत्यत्र वर्तते, तस्मात् तादृशं सादृश्यमादाय घड़ा इति शब्दः घटशब्दं स्मारयति। अव्युत्पन्नानां पामराणां विषये तु तेषां कदापि साधुशब्दज्ञानाभावात् साधुशब्दं स्मृत्वा अर्थोपस्थितिरिति वक्तुं न शक्यते। अतस्तेषां विषये तु अन्यैव प्रक्रिया आदर्तव्या। तथा हि तेषाम् अपभ्रंशश्रवणे तत्र शब्दे साधुत्वभ्रमादर्थोपस्थितिरिति न असाधुशब्दस्य वाचकत्वं सिद्ध्यति। ननु अन्यप्रकारकत्वेन ज्ञातस्यैव तदभाववत्तत्प्रकारकज्ञानरूपभ्रमसम्भवेन पामराणां शक्तिप्रकारकघटादिसाधुपदविशेष्यकज्ञानाभावेन गगर्यादिशब्दे कथं भ्रमोपपत्तिरिति चेत् उच्यते। यस्य घटपदं घटत्वावच्छिन्ननिरूपितशक्तिमत् इति ज्ञानं विद्यते तस्य यथा कथञ्चित् गगरीति पदं घटत्वावच्छिन्ननिरूपितशक्तिमत् इति भ्रमो जातः। तदनन्तरं गगरीति पदं घटत्वावच्छिन्ने शक्तमिति पामराणां ज्ञानपरम्परा जातेति प्राथमिकज्ञानगतभ्रमत्वमादाय
साजात्याद् उत्तरोत्तरस्मिन् ज्ञाने भ्रमत्व व्यवहारः। अतः अव्युत्पन्नानां विषयेपि असाधुशब्दस्य न अर्थोपस्थापकत्वम् अपि तु साधुशब्दज्ञानस्यैवेति न असाधुशब्दानां वाचकत्वापत्तिः। अतो न अपभ्रंशेषु शक्तिरिति नैयायिकसिद्धान्तः। प्रियछात्राः, पाठस्य आरम्भे मया उक्तं किमस्य पाठस्य उद्देश्यमिति निरूपणावसरे न्यायमत अनुवादिकाः वाक्यपदीयकारिकाः याः अत्र उल्लिखिताः तेषां विवरणम् इति। तस्मात् इदानीम् उक्तार्थस्य वाक्यपदीयानुवादः कथमस्ति इति पश्यामः। एतावत्पर्यन्तं यत् न्यायमतमनूदितं तस्य मतस्य अनुवादः हरिणा स्वकीये वाक्यपदीये सम्यक् कृतः। एतन्मतानुवादिकाः कारिकाः नागेशेन प्रकृते सन्दर्भे उद्धृताश्च। कथं ताः कारिकाः न्यायमतमनुवदन्ति इति इदानीं पश्यामः। तथा हि ते साधुष्वनुमानेन प्रत्ययोत्पत्तिहेतवः तादात्म्यम् उपगम्येव शब्दार्थस्य प्रकाशकाः। ते साधुष्वनुमानेन प्रत्ययोत्पत्तिहेतवः तादात्म्यम् उपगम्येव शब्दार्थस्य प्रकाशकाः इति। अत्र पूर्वार्धं तावत् न्यायमतप्रदर्शितरीत्या व्युत्पन्नानां विषये उक्तम्, द्वितीयार्धं तावत् अव्युत्पन्नानां विषये उक्तम्। तथा हि ते अर्थात् असाधुशब्दाः अपभ्रंशाश्च शब्दाः प्रत्ययोत्पत्तिहेतवः शाब्दबोधजनका भवन्ति इत्यर्थः। असाधूनां कथं शाब्दबोधजनकत्वमिति चेत् उच्यते साधुष्वनुमानेन। साधुषु इति वैषयिकसप्तमी, अनुमानशब्दः ज्ञानपरः। एवञ्च ते अपभ्रंशाः साधुविषयकस्मरणेन अर्थात् स्वघटकवर्णवप्त्वरूपसादृश्यसम्बन्धेन साधुशब्दस्मरणमुत्पाद्य प्रत्ययोत्पत्तिहेतवः शाब्दबोधजनकाः इति कारिकायाः अन्वयः। कारिकाय अर्थश्च। एवं रीत्या पूर्वार्धेन नैयायिकैः यदुक्तं व्युत्पन्नानां विषये तत्स्पष्टमेवानूदितं वाक्यपदीयकारेण। वाक्यपदीयकर्ता भर्तृहरिः अत्र न केवलं न्यायमतमनुवदति अपि तु तन्मतसाधकं दृष्टान्तमपि रमणीयेन श्लोकेन प्रदर्शयति। तथा हि वर्तते सा कारिका। अम्बाम्बेति यदा बालः शिक्ष्यमाणः प्रभाषते अव्यक्तं तद्विदान्तेन व्यक्ते भवति निश्चयः। अम्बाम्बेति यदा बालः शिक्ष्यमाणः प्रभाषते अव्यक्तं तद्विदान्तेन व्यक्ते भवति निश्चय इति। अम्बा अम्बा इति साध्वानुपूर्वी शिक्ष्यमानो बालः यदि म्बेति अव्यक्तं भाषते तदा तेन अव्यक्तेन ध्वनिना तद्विदां साधुशब्दज्ञानवतां व्यक्ते साधुशब्दविषयके ज्ञाने सति निश्चयः शाब्दबोधनिश्चयो भवति इति कारिकार्थः। अयञ्च दृष्टान्तः बहु सम्यक् न्यायमतं समर्थयति। बालस्य अव्यक्ता वाक् साधुशब्दं स्मारयित्वा शाब्दबोधं निश्चाययतीति दृष्टान्तेन नैयायिकैरिद्युक्तं तद्दृढीकृतं वाक्यपदीयकारेण। ते साधुष्वनुमानेनेति कारिकायाम् उत्तरार्धेन तावत् अव्युत्पन्नानां पामराणां साधुशब्दभ्रमात् शाब्दबोध इत्युक्तं तदनूद्यते। तथा हि तादात्म्यम् उपगम्य इव शब्दार्थस्य प्रकाशकाः इति वाक्यपदीयम्। यथा साधुशब्दाः अर्थेन तादात्म्यमापन्ना इति अर्थप्रकाशकाः अर्थात् अर्थोपस्थितिजनकाः तथा असाधुशब्दा अपि अर्थतादात्म्यम् उपगम्य इव अर्थाभेदमापन्ना इव
अर्थस्य प्रकाशकाः अर्थोपस्थितिजनकाः इत्यर्थः। अत्र इव शब्दः तादात्म्यम् उपगम्य इत्यत्रैव अन्वेति न तु साधुशब्दा इवेति अन्वयः कार्यः। तथा सति साधुशब्दा इव असाधुशब्दा अपि अर्थतादात्म्यं प्राप्य अर्थोपस्थितिजनकाः इति अनिष्टं प्रसज्येत। वस्तुतः अर्थाभेदमनापन्नाश्चेदपि अर्थाभेदमापन्ना इव शब्दार्थस्य प्रकाशकाः भवन्तीति कारिकाया अर्थः। अतः अनेन उत्तरार्धेन पामराणां विषये यदुक्तं शक्तिभ्रमाच्छाब्दबोध इति तत् स्पष्टमेव इहाभिहितम्। अर्थाभेदमापन्ना इव इति कथनेन असाधुशब्देषु साधुत्वभ्रम इति कथितप्रायमेव। एवं रीत्या वाक्यपदीये न्यायमतानुवादो लभ्यते इति द्रष्टव्यम्। प्रिय छात्राः, इदानीम् अपभ्रंशविषये नैयायिकानां मतं किम् अस्ति इति भवद्भिः श्रुतम्। इतः परं नागेशः कथं नैयायिकमतं दूषयति इति पश्यामः। नैयायिका हि द्विधा स्वमतम् उपस्थापयामासुः। व्युत्पन्नानां विषये एकया रीत्या, अव्युत्पन्नानां विषये अपरया रीत्या। व्युत्पन्नानां विषये तु असाधुशब्दः साधुशब्दं स्मारयति, एवं स्मारितात् साधुशब्दात् बोध इति। अव्युत्पन्नानां विषये तु असाधुष्वेव साधुत्वभ्रमाच्छाब्दबोध इत्युक्तम्। तत्र प्रथमं यदुक्तं साधुशब्दस्मरणेन शाब्दबोध इति तदयुक्तम्। यतोहि सर्वत्र साधुशब्दस्मरणद्वारैव बोध इत्यनुभवो नास्ति। साधुशब्दस्मरणं विनापि शाब्दबोधदर्शनात् साधुशब्दस्मरणमुखेनैव अर्थप्रतिपत्तिरिति यदुक्तं तदसाधु। साधुशब्दस्मरणं विना शाब्दबोध इत्यनुभव एव असाधुः। कारणं विना कार्यस्य कुत्रापि अदर्शनात् शाब्दबोधो दृष्टश्चेत् तर्हि फलबलेन अवश्यं कारणं साधुशब्दस्मरणम् अनुमेयं भवति। अतो नोक्तदोष इति चेत् तर्हि तन्मतं दूषणान्तरग्रस्तमपि भवति। तथा हि तेषाम् अपभ्रंश बोध्यार्थवाचक साधुशब्दज्ञानं नास्ति। तेषाम् अपभ्रंश श्रवणोत्तरं कथं साधुशब्दस्मरणं स्यात्, कथं वा शाब्दबोधः स्यात्? यतोहि अनुभूत एव स्मर्यते। तेषां तु साधुशब्दज्ञानस्यैव अभावेन अनुभवाभावेन साधुशब्दस्मरणासम्भवात् कथं तत्र शाब्दबोध उपपादयितुं शक्येत? तथा च तेषां शाब्दबोधा अनापत्तिः। अपि च उच्चार्यमाणः शब्दः स्मृत्यात्मको भवति, उच्चार्यमाणः शब्दः सम्प्रत्यायको भवति, न तु सम्प्रतीयमानः इति महाभाष्यवाक्यमस्ति। तच्च स्पष्टं प्रतिपादयति यत् साक्षादुच्चारित एव शब्दः अर्थोपस्थितिं जनयति, न तु केनचित् प्रकारेण प्रतीतः। तथा सति यदि प्रकृते साक्षादुच्चारितस्तु अपभ्रंशः, प्रत्यायकस्तु स्मारितः साधुशब्दः इति कथं वा स्वीकर्तुं शक्यते? तथा सति महाभाष्यविरोधापत्तेः। अतः उच्चारितः असाधुशब्द एव प्रत्यायक इति स्वीकर्तव्यम्। तच्च असाधुष्वपि शक्तिं विना नैव संगच्छते इति अपभ्रंशेषु शक्तिः सिद्ध्यति। न्यायमते द्वितीयः प्रकारः यः उक्तः अव्युत्पन्नानां विषये असाधुशब्देषु साधुत्वभ्रमाच्छाब्दबोध इति तदपि अयुक्तम्। यतोहि भ्रमः साधारणधर्ममूलकः। यथा शुक्तौ रजतत्वभ्रमः शुक्तिरजतयोः चाकचक्यरूपसाधारणधर्ममूलकः। उभयत्रापि चाकचक्यमस्तीत तदेव चाकचक्यं द्रष्टुः रजतत्वभ्रममुत्पादयति। तद्वत् प्रकृते असाधुशब्दस्य साधुशब्दस्य च कथञ्चित् सादृश्यम् उपपादयितुं नैव शक्यते।
घड़ा इत्यपभ्रंशे घट इति साधुशब्दस्य सादृश्ये सत्यपि तस्मिन्नेवार्थे प्रयुक्ते गगरीति अपभ्रंशे स्वघटक यत्किंचित् वर्णवत्वरूप सादृश्यं नास्ति इति ततो बोध अनापत्तिः अतो अपभ्रंशेषु शक्तिरेव स्वीकर्तव्येति नैयायिक सिद्धान्तभङ्गः इति न्यायमतदूषणं नागेशेन क्रियते। एवं न्यायमते निरस्ते सति स्वयं अपभ्रंशेषु शक्तिः सिद्धा भवति। एवं सत्यपि नागेशः अपभ्रंशे शक्तिसाधनाय बहूनि युक्त्यन्तराण्यपि प्रदर्शयति। तद् किमिति इदानीं पश्यामः। एतावता प्रयासेन अपभ्रंशेषु शक्तौ साधितायामपि न्यायमतानुकूलाः तर्काः ग्रन्थाश्च वर्तन्ते एव। यदि नैयायिकैरेषा प्रक्रिया आश्रिता तर्हि युक्तं खण्डनं स्यात्। किन्तु न्यायमते न केवलं नैयायिकानां सम्मतिः अपि तु जैमिनिमहर्षेः संवादोऽपि वर्तते। तथा चोक्तं जैमिनिना तदशक्तिश्चानुरूपत्वात् इति। तदशक्तिः इत्यस्य तेषाम् अशक्तिः इति विग्रहः। तेषाम् अपभ्रंशानां न शक्तिः किन्तु शक्तिभ्रम एव। कुतः शक्तिभ्रमः? अनुरूपत्वात् सादृश्यात्। गोरूपार्थबोधनाय प्रयोगस्तु गव्यादेः इति जैमिनिमहर्षिणापि असाधुषु साधुत्वभ्रम एव उपपादित इति पूर्वपक्षीययुक्तिः सुदृढा अस्ति इति अपभ्रंशेषु शक्तिसाधनाय युक्त्यन्तराणि प्रदर्शयति नागेशः। यदि साधुशब्देष्वेव शक्तिः असाधुशब्देषु साधुत्वभ्रमः तदा आरोपितसाधुत्ववतः असाधुशब्दस्य शक्तिः कल्पनीया उत अनारोपितसाधुत्ववतः साधुशब्दस्य शक्तिः कल्पनीया वेति विनिगमनाविरहः। अतः विनिगमनाविरहात् उभयोरपि शक्तिः सिद्ध्यति। न च अस्ति विनिगमन। सकलदेशपरिगृहीतत्वं हि विनिगमना दृश्यते। साधुशब्दाः शिष्टैः सकलदेशवृत्तित्वेन परिगृहीताः सन्ति। असाधुशब्दास्तु तद्देशनियतत्वेन न तथा परिगृहीताः शिष्टैः। अतः संस्कृतशब्दानां भाषाशब्दानां च विनिगमनाविरहो नैव प्रदर्शयितुं शक्यते इति चेत् न। यतोहि संस्कृतस्यापि सकलदेशपरिगृहीतत्वं नास्ति। शवतिर्गतिकर्म कंबोजेषु विकार एवैनमार्या भाषन्ते इति महाभाष्यवचनात् संस्कृतशब्दानामपि सकलदेशपरिगृहीतत्वं नास्ति इति गम्यते। यतोहि तत्र स्पष्टम् उक्तं यत् शवधातुः कंबोजेषु गत्यर्थकः अन्यत्र तावत् तद्विरुद्धार्थकः इति। एवं सकलदेशशिष्टपरिगृहीतत्वस्य संस्कृतेऽप्यभावेन तस्य विनिगमकत्वं नैव सम्भवति। अतो विनिगमनाभावात् उभयत्रापि शक्तिः सिद्ध्यति। अपि च आलङ्कारिकैः वाचका अपि कुत्रचित् व्यञ्जका भवन्तीति निरूपणीये उदाहरणत्वेन किञ्चित् प्रदर्शनीयम्। तदा तैः उण्ण अपवोहरं पेक्षि ऊण जयि वसति ता वससु इति प्राकृतभाषाश्लोकः उदाहृतः। अत्र पयोधरो मेघः स्तनश्चेति श्लेषः। पवोहर शब्दः व्यञ्जनया उपभोगक्षमत्वस्य सूचकः, स च स्तनस्य वाचकः। अस्तु यत्किञ्चित् प्रकृते अस्माकं किमिति चेत् वाचकोऽपि व्यञ्जको भवतीत्यत्र पवोहर इति अपभ्रंशशब्दः आलङ्कारिकैः उदाहृतः। यदि अपभ्रंशेषु शक्तिर्न स्यात् तर्हि अपभ्रंशानां वाचकत्वोदाहरणम् असङ्गतं स्यात्। तस्मात् अवश्यमपभ्रंशानामपि शक्तिः स्वीकर्तव्या। अपि च
అసాధుషు శక్తి భ్రమ ఏవేతి తదా నిర్ణయో భవతి యదా తత్ర బాధబుద్ధి స్యాత్. యథా శుక్తౌ ఇదం రజతం ఇది బుద్ధేః నేదం రజతమితి బాధబుద్ధిదియా భ్రమత్వం నిర్ణీయతే. తద్వత్ ప్రకృతే గగరీశబ్దః వాచకత్వాభావాన్ ఇది బాధబుద్ధేరభావాత్ న శక్తిభ్రమः సిద్ధ్యతి. అపి చ సాధౌ ప్రయుక్తే సతి శక్తత్వేన అభిమతానాం సంస్కృతశబ్దానాం అజ్ఞానాత్ యది స్త్రీశూద్రబాలానాం అర్థసంశయో భవతి తదా భాషాశబ్దేన అర్థనిశ్చయः క్రియమాణः లోకే అనుభవసిద్ధో వర్తతే. యది భాషాశబ్దానాం అవాచకత్వం స్యాత్ తదా తైః శబ్దైః అర్థనిర్ణయస్య అసంభవः స్యాత్. అతః అపభ్రంశేషు శక్తి స్వీకర్తవ్యైవేతి నాగేశ సిద్ధాంతః. ప్రియ ఛాత్రాः, एतावत्पर्यन्तम् अपभ्रंशे शक्ति विचारः इति शीर्षकमधिकृत्य भवद्भिः श्रुतं. सिंहावलोकन्यायेन एकवारं पुनः तस्य पाठस्य सारं शृणुमः. विगतपाठवत् पाठोऽयमपि एकमेव विषयम् अवलम्ब्य प्रवृत्तः. विगतः पाठः शब्दप्रामाण्यविषयमवलम्ब्य प्रवृत्तश्चेत् पाठोऽयम् अपभ्रंशेषु शक्तिसाधनमेकं विषयमवलम्ब्य प्रवृत्तः. अत्र च विचारे मुख्याः पूर्वपक्षिणः नैयायिकाः. ते हि अपभ्रंशानां शक्तिं नाङ्गीकुर्वन्ति, किन्तु व्युत्पन्नानाम् अपभ्रंशश्रवणेन साधुशब्दश्रवणं जायते ततो बोधो भवति. अव्युत्पन्नानां तु असाधुषु साधुत्वभ्रमात् बोध इति तेषां वादः. किन्तु वैयाकरणैः नैतदभ्युपगम्यते. यतोहि सर्वत्र साधुशब्दस्मरणद्वारैव बोध इति अनुभवो नास्ति. साधुशब्दस्मरणं विनापि बहुत्र शाब्दबोधो अनुभवसिद्धः. अतो नैयायिकोक्तकल्पनायाः तत्र व्यभिचारः. अपि च उच्चारित एव बोधक इति वचनात् उच्चारितस्य अपभ्रंशस्यैव वाचकत्वं स्वीकर्तव्यं न तु स्मारितस्य साधुशब्दस्य. एवमेव शक्तिभ्रमाद्बोध इत्यपि असङ्गतम्. भ्रमस्तु साधारणधर्ममूलकः. घट इति साधुशब्दस्य गगरीति असाधुशब्दस्य च सादृश्यस्यैव अभावेन कथं तस्मिन् शब्दे भ्रमः स्यात्. अपि च आलङ्कारिकैः वाचकानां व्यञ्जकत्वनिरूपणावसरे प्राकृतशब्दाः उदाहृताः. यदि अपभ्रंशानां वाचकत्वं न स्यात् तर्हि कथं तैः वाचकत्वोदाहरणं प्रदर्शितम्. अपि च शक्तत्वेन अभिमतसंस्कृतशब्दम् अजानतां साधुशब्दोच्चारणे सति यदि अर्थे संशयो भवति तर्हि भाषाशब्देन अर्थनिश्चयः क्रियते. यदि तेषां वाचकत्वमेव न स्यात् तदा कथं भाषाशब्दैः अर्थनिश्चयः स्यात्. तस्मात् अपभ्रंशेषु शक्तिरस्ति इति स्वीकर्तव्यम् इति पाठस्यास्य सारभूतः अंशः. एतावता अयं पाठः समाप्तिं गच्छति. नमस्कारः.